श्री हनुमद्रक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं
सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं
शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम्
अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं
पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ
दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दौर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यतवीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे इति श्री हनुमद्रक्षास्तोत्रम् श्री हनुमतार्पणमस्तु। ओम श्री हनुमद्देवाय नमः।